चलन्त्यामम्बायां प्रचलति समस्ते परिजने सवेगं संयाते कनकलतिकालङ्कृतिभरे समन्तादुत्तालस्फुरितपदसम्पातजनितैर्झणत्कारैस्तारैर्झणझणितमासीन्मणिगृहम् चञ्चद्वेत्रकराभिरङ्गविलसत् भूषाम्बराभिः पुरो यान्तीभिः परिचारिकाभिरमरभ्राते समुत्सारिते रुद्धे निर्जरसुन्दरीभिरभितः कक्षान्तरे निर्गतम् वन्दे नन्दितशम्भुनिर्मलचिदानन्दैकरूपम् महः वेदाः पादतले पतत्ययमसौ विष्णुर्नमत्यग्रतः शम्भुर्देहि दृगञ्चलं सुरपतिं दूरस्थमालोकय इत्येवं परिचारिकाभिरुदिते सम्माननां कुर्वती दृग्द्वन्द्वेन यथोचितं भगवती भूयाद्विभूत्यै मम मन्दं चारणसुन्दरीभिरभितो यान्तीभिरुत्कण्ठया नामोच्चारणपूर्वकं प्रतिदिशं प्रत्येकमावेदितान् वेगादक्षिपथं गतान् सुरगणानालोकयन्ती शनैर्दित्सन्ति चरणाम्बुजं पथि जगत् पायान्महेशप्रिया अग्रे केचन पार्श्वयोः कतिपये पृष्ठे परे प्रस्थिता आकाशे समवस्थिताः कतिपये दिक्षु स्थिताश्चापरे सम्मर्दं शनकैरपास्य पुरतो दण्डप्रणामान्मुहुः कुर्वाणाः कतिचित्सुरा गिरिसुते दृक्पातमिच्छन्ति ते अग्रे गायति किन्नरी कलपदं गन्धर्वकान्ताशनै रातोद्यानि च वादयन्ति मधुरं सव्यापसव्यस्थिताः कूजन्नूपुरनादमञ्जुपुरतो नृत्यन्ति दिव्याङ्गना गच्छन्तः परितः स्तुवन्ति निगमः स्तुत्या विरिञ्च्यादयः कस्मैचित् सुचिरादुपासितमहामन्त्रौघसिद्धिं क्रमादे कस्मै भवनिस्पृहाय परमानन्दस्वरूपां गतिम् अन्यस्मै विषयानुरक्तमनसे दीनाय दुःखापहम् द्रव्यं द्वारसमाश्रिताय ददतीं वन्दामहे सुन्दरीम् नम्रीभूय कृताञ्जलिप्रकटितप्रेम प्रसन्नानने
मन्दं गच्छति सन्निधौ सविनयात् सोत्कण्ठमोघत्रये नानामन्त्रगणं तदर्थमखिलं तत्साधनं तत्फलं व्याचक्षाणमुदग्रकान्तिकलये यत्किञ्चिदाद्यं महः तव दहनसदृक्षैरीक्षणैरेव चक्षुर्निखिलपशुजनानां भीषयद्भीषणास्याम् तव दहनसदृक्षैरीक्षणैरेव चक्षुर्निखिलपशुजनानां भीषयद्भीषणास्यम् कृतवसति परेश प्रेयसि द्वारनित्यं शरभमिथुनमुच्चैर्भक्तियुक्तो नतोऽस्मि कल्पान्ते सरसैकदा समुदितानेकार्कतुल्यप्रभाम् रत्नस्तम्भनिबद्धकाञ्चनगुणस्फूर्जन्वितानोत्तमाम् कर्पूरागरुगर्भवर्तिकलिका प्राप्तप्रदीपावलीम् श्रीचक्राकृतिमुल्लसन्मणिगणां वन्दामहे वेदिकाम् स्वस्थानस्थितदेवतागणवृते बिन्दौ मुदा स्थापितम् नानारत्नविराजिहेमविलसत्कान्तिच्छटादुर्दिनम् चञ्चत्कौसुमतूलिकासनयुतं कामेश्वराधिष्ठितम् नित्यानन्दनिदानमम्ब सततं वन्दे च सिंहासनम् वदद्भिरभितो मुदा जय जयेति वृन्दारकैः कृताञ्जलिपरम्परा विदधति कृतार्थादृशा अमन्दमणिमण्डलीखचितहेमसिंहासनम् सखीजनसमावृतम् समधितिष्ठदाक्षायणी कर्पूरादिकवस्तुजातमखिलं सौवर्णभृङ्गारकम् ताम्बूलस्य करण्डकं मणिमयं चैलाञ्चलं दर्पणम् विस्फूर्जन्मणिपादुके च दधतीः सिंहासनस्याभितस्तिष्ठन्तीः परिचारिकास्तव सदा वन्दामहे सुन्दरी त्वदमलबपुरुद्यत् कान्तिकल्लोलजालैः स्फुटमिव दधतीभिर्बाहुविक्षेपलीलाम् मुहुरपि च विधूते चामरग्राहिणीभिः सितकरकरशुभ्रे चामरे चालयामि प्रान्तस्फुरद्विमलमौक्तिकगुच्छ
वक्षजालम् चञ्चन्महामणिविचित्रितहेमदण्डम् उद्यत्सहस्रकरमण्डलचारुहेमच्छत्रम् महेशमहिले विनिवेशयामि उद्यत्तावगदेहकान्तिपटली सिन्दूरपूरप्रभा शोणीभूतमुदग्रलोहितमणिच्छेदानुकारिच्छवि दूरादादरनिर्मिताञ्जलिपुटैरालोक्यमानं सुराव्यूहैः काञ्चनमातपत्रमतुलं वन्दामहे सुन्दरम् सन्तुष्टां परमामृतेन विलसत्कामेश्वराङ्कस्थितां पुष्पौघैरभिपूजितां भगवतीं त्वां वन्दमानामुदा स्फूर्जत्तावगदेहरश्मिकलना प्राप्तस्वरूपाभिधाः श्रीचक्रावरणस्थिताः सविनयं वन्दामहे देवताः आधारशक्त्याधिकमाकलय्य मध्ये समस्ताधिकयोगिनीं च मित्रेशनाथाधिकमत्रनाथ चतुष्टयं शैलसुते नतोऽस्मि त्रिपुरासुधार्णवासन मारभ्य त्रिपुरमालिनी यावत् आवरणाष्टकसंस्थित मासनषट्कं नमामि परमेशी ईशाने गणपं स्मरामि विचरद्विघ्नान्धकारच्छिदम् वायव्ये बटुकं च कज्जलरुचिं व्यालोपवीतान्वितम् नैऋत्ये महिषासुरप्रमथिनीं दुर्गां च सम्पूजयन्नाग्नेये खिलभक्तरक्षणपरं क्षेत्राधिनाथं भजे उड्यानजालन्धरकामरूप पीठानिमान् पूर्णगिरिप्रसक्तान् त्रिकोणदक्षाग्रिमसभ्यभाग मध्यस्थितान् सिद्धिकरान् नमामि लोकेशः पृथिवी पतिर्निगदितो विष्णुर्जलानां प्रभु लोकेशः पृथिवीपतिर्निगदितो विष्णुर्जलानां प्रभुस्तेजोनाथ उमापतिश्च मरुतामीशस्तथा चेश्वरः आकाशाधिपतिः सदाशिव इति प्रेताभिधामागता नेतांश्चक्रबहिः स्थितान् सुरगणान् वन्दामहे सादरम् तारानाथकलाप्रवेशनिगमभ्याजाद्गता सुप्रथम्
त्रैलोक्ये तिथिषु प्रवर्तितकला काष्ठादिकालक्रमम् रत्नालङ्कृतिचित्रे वस्त्रललितं कामेश्वरी पूर्वकम् नित्या षोडशकं नमामि लसितं चक्रात्मनोरन्तरे तारानाथ कला प्रवेश निगमभ्याजाद्गता सुप्रथम् त्रैलोक्ये तिथिषु प्रवर्तित कला काष्ठादिकालक्रमम् रत्नालङ्कृतिचित्रवस्त्रललितं कामेश्वरी पूर्वकम् नित्या षोडशकं नमामि लसितं चक्रात्मनोरन्तरे तारानाथ कला प्रवेश निगमभ्याजाद्गता सुप्रथम् त्रैलोक्ये तिथिषु प्रवर्तित कला काष्ठादिकालक्रमम् रत्नालङ्कृतिचित्रवस्त्रललितं कामेश्वरी पूर्वकम् नित्या षोडशकं नमामि लसितं चक्रात्मनोरन्तरे हृदि भावितदैवतं प्रयत्नाभ्युपदेशानुगृहीत भक्तसङ्घम् स्वगुरुक्रमसंज्ञचक्रराज स्थितमोघत्रय मानतोऽस्मि मूर्ध्ना हृदयमथ शिरः शिखाखिलाद्ये कवचमथो नयनत्रयं च देवी मुनिजन परिचिन्तितं तथास्त्रम् स्फुरतु सदा हृदये षडङ्गमेतत् त्रैलोक्यमोहनमिति प्रथितेतु चक्रे चञ्चद्विभूषणगणित्रिपुराधिवासे रेखात्रये स्थितवती रणिमादिसिद्धि मुद्रा नमामि सततं प्रकटाभिधास्ताः त्रैलोक्यमोहनमिति प्रथितेतु चक्रे चञ्चद्विभूषणगण त्रिपुराधिभासे रेखात्रये स्थितवती रणिमादिसिद्धिर्मुद्रा नमामि सततं प्रकटाभिधास्ताः त्रैलोक्यमोहनमिति प्रथितेतु चक्रे चञ्चद्विभूषणगण त्रिपुराधिवासे रेखात्रये स्थितवती रणिमादिसिद्धिर्मुद्रा नमामि सततं प्रकटाभिधास्ताः सर्वाशा परिपूरके वसुदलद्वन्द्वेन बिभ्राजिते विस्फूर्जत्त्रिपुरेश्वरी निवसतौ चक्रे स्थिता नित्यशः कामाकर्षणिकादयो मणिगणभ्राजिष्णु दिव्याम्बरा योगिन्यः प्रदिशन्तु काङ्क्षितफलम्
विख्यात गुप्ताभिदाः सर्वाशा परिपूरके वसुदलद्वन्द्वेन बिभ्राजिते विस्फूर्जत् त्रिपुरेश्वरी निवसतौ चक्रे स्थिता नित्यशः कामाकर्षणिकादयो मणिगणभ्राजिष्णुदिव्याम्बरा योगिन्यः प्रदिशन्तु काङ्क्षितफलम् विख्यातगुप्ताभिदाः महेशि वसुभिर्दलैर्लसति सर्वसंक्षोभणे विभूषणगणस्फुरत् त्रिपुरसुन्दरी सद्मनी अनङ्गकुसुमादयो विविधभूषणोद्भासिता दिशन्तु मम काङ्क्षितं तनुतराश्च गुप्ताभिदाः लसद्युग दशार्गे स्फुरति सर्वसौभाग्यदे शुभाभरणभूषितत्रिपुरसुन्दरी मन्दिरे स्थिता दधतु मङ्गलम् सुभग सर्वसंक्षोभिणी मुखा सकलसिद्धयो विदितसम्प्रदाया विधाः बहिर्दशारे सर्वार्था साधके त्रिपुराश्रयाः कुलकौलाभिदाः पान्तु सर्वसिद्धिप्रदायिकाः अन्तःशोभितशारकेति ललिते सर्वादिरक्षाकरे मालिन्या त्रिपुराद्यया विरचिता वासे स्थितं नित्यशः नानारत्नविभूषणं मणिगणभ्राजिष्णुदिव्याम्बरं सर्वज्ञादिकशक्तिवृन्दमनिशं वन्दे निगर्भाभिधम् सर्वरोगहरेष्टारे त्रिपुरासिद्धयान्विते रहस्ययोगिनीर्नित्यं वशिन्याद्या नमाम्यहम् सर्वरोगहरेष्टारे त्रिपुरासिद्धयान्विते रहस्ययोगिनीर्नित्यं वशिन्याद्या नमाम्यहम् सर्वरोगहरेष्टारे त्रिपुरासिद्धयान्विते रहस्ययोगिनीर्नित्यं वशिन्याद्या नमाम्यहम् च्यूताशोकविकासिकेतकरजः प्रोद्भासिनी नीलाम्बुज प्रस्फुरन्नवमल्लिकासमुदितैः पुष्पैः शरान्निर्मितान् रम्यं पुष्पसरासनं सुललितं पाशं तथा चाङ्कुशं
वन्दे तावकमायुधं परशिवे चक्रान्तराले स्थितम् च्यूताशोकविकासिकेतकरजः प्रोद्भासि नीलाम्बुजो प्रस्फुर्जन्नवमल्लिकासमुदितैः पुष्पैः शरान्निर्मितान् रम्यं पुष्पसरासनं सुललितं पाशं तथा चाङ्कुशं वन्दे तावकमायुधं परशिवे चक्रान्तराले स्थितम् त्रिकोण उदितप्रभे जगति सर्वसिद्धिप्रदे युते त्रिपुरयाम्बया स्थितवती च कामेश्वरी तनोतु मम मङ्गलं सकलशर्म वज्रेश्वरी करोतु भगमालिनी स्फुरतु मामके चेतसि सर्वानन्दमये समस्तजगदामाकाङ्क्षिते वैन्दवे वैरव्या त्रिपुराद्यया विरचिता वासे स्थिता सुन्दरी आनन्दोल्लसिते क्षणामणिगणभ्राजिष्णुभूषाम्बरा विस्फुर्जद्वदना परापररः सा पातु मां योगिनी उल्लसत्कनककान्तिभासुरम् सौरभस्फुरणभासिताम्बरम् दूरतः परिहृतं मधुव्रतैरर्पयामि तव देवि चम्पकम् वैरमुद्धतमपास्य शम्भुना मस्तके विनिहतं कलाच्छलात् गन्धलुब्धमधुपाश्रितं सदा केतकी कुसुममर्पयामि ते चूर्णीकृतं द्रावगिव पद्मजेन त्वदाननस्पर्धिषुधांशुबिम्बम् समर्पयामि स्फुटमञ्जलिस्थं विकासिजाति कुसुमोत्करं ते अगरुबहलधूपाजस्रसौरभ्यरम्यां मरकतमणिराजी राजिहारिश्रीगाभां दिशि विदिशि विसर्पद्गन्धलुब्धालिमालां बकुलकुसुममालां कण्ठपीठेऽर्पयामि अगरुबहलधूपाजस्रसौरभ्यरम्यां मरकतमणिराजी राजि हारिस्रगाभां दिशि विदिशि विसर्पद्गन्धलुब्धालिमालां बकुलकुसुममालां कण्ठपीठेऽर्पयामि अगरुबहलधूपाजस्रसौरभ्यरम्यां
मरकतमणिराजिराजिहारिश्रगाभां दिशि विदिशि सर्पगन्धलुब्धालिमालां बकुल कुसुममालां कण्ठपीठेऽर्पयामि। ईङ्कारोर्ध्वगबिन्दुराननमधो बिन्दुद्वयं च स्तनौ त्रैलोक्ये गुरुगम्यमेतदखिलं हार्दं च रेखात्मकम्। इत्थं कामकलात्मिकां भगवती मन्तः समाराधयन् नानन्दाम्बुधिमज्जने प्रलभतामानन्दथुं सज्जनः। धूपं ते गरुसम्भवं भगवति प्रोल्लासिगन्धोद्धुरम् दीपं चैव निवेदयामि महसा हार्दान्धकारच्छिदम्। रत्नस्वर्णविनिर्मितेषु परितः पात्रेषु संस्थापितम् नैवेद्यं विनिवेदयामि परमानन्दात्मिके सुन्दरी। जातिकोरकतुल्यमोदनमिदं सौवर्णपात्रे स्थितम् शुद्धान्नं शुचि मुद्गमाशचणकोद्भूतास्तथा सूपकाः प्राज्यं माहिषमाज्यमुत्तममिदं हय्यङ्गवीनं पृथक् पात्रेषु प्रतिपादितं परशिवे तत्सर्वमङ्गीकुरु। जातिकोरकतुल्यमोदनमिदं सौवर्णपात्रे स्थितम् शुद्धान्नं शुचिमुद्गमाशचणकोद्भूतास्तथा सूपकाः प्राज्यं माहिषमाज्यमुत्तममिदं हय्यङ्गवीनं पृथक् पात्रेषु प्रतिपादितं परशिवे तत्सर्वमङ्गीकुरु। शिम्बीशूरणशाकबिम्बबृहती कूष्माण्डकोशातकी वृन्ताकानि पटोलकानि मृदुना संसारितान्यग्निना सम्पन्नानि च बेसबारविसरैर्दिव्यानि भक्त्या कृतान्यग्रे ते विनिवेदयामि गिरिजे सौवर्णपात्रव्रजे। निम्बूकार्द्रकचूतकन्दकदली कौशातकी कर्कटी धात्री बिल्वकरीरकैर्विरचितान्यानन्दचिद्विग्रहे राजीभिः कटुतैलसैन्धवहरिद्राभिः स्थितान् पातये सन्धानानि निवेदयामि गिरिजे भूरि प्रकाराणि ते। सीतयाञ्चित लड्डुकब्रजान् मृदुपूपान् मृदुलाश्च पूरिकाः परमान्नमिदं च पार्वती प्रणयेन प्रतपादयामि ते। सीतयाञ्चित लड्डुकब्रजान् मृदुपूपान् मृदुलाश्च
पूरिकाः परमान्नमिदं च पार्वती प्रणयेन प्रतिपादयामि ते दुग्धमेतदनले सुसाधितं चन्द्रमण्डलनिभं तथा दधि फाणितं शिखरिणीं सितासितां सर्वमम्ब विनिवेदयामि ते अग्रे ते विनिवेद्य सर्वमभितं नैवेद्यमङ्गीकृतम् अग्रे ते विनिवेद्य सर्वममितं नैवेद्यमङ्गीकृतं ज्ञात्वा तत्त्वचतुष्टयं प्रथमतो मन्ये सुतृप्तां ततः देवीं त्वां परिशिष्टमम्ब कनकामत्रेषु संस्थापितं शक्तिभ्यः समुपाहरामि सकलं देवेशि शम्भुप्रिये वामेन स्वर्णपात्रे मनुपम परमान्नेन पूर्णां दधाना मन्येन स्वर्णदर्वीं निजजनहृदया भीष्टदां धारयन्ति सिन्दूरारक्तवस्त्रां विविधमणिलसद्भूषणां मेचकाङ्गीं तिष्ठन्तीमग्रतस्ते मधुमदमुदितामन्नपूर्णां नमामि पङ्क्त्योपविष्टान् परितस्तु चक्रं शक्त्या स्वया लिङ्गितवामभागान् सर्वोपचारैः परिपूज्य भक्त्या तवाम्बिके पारिषदान् नमामि परमामृतमत्तसुन्दरी गणमध्यस्थिततर्कभासुरम् परमामृतमोघघूर्णिते क्षणम् किमपि ज्योतिरुपास्महे परम् दृश्यते तव मुखाम्बुजं शिवे श्रूयते स्फुटमनाहतध्वनिः अर्चने तव गिरामगोचरे न प्रयाति विषयान्तरं मनः त्वन्मुखाम्बुजविलोकनोल्लसत् प्रेम निश्चल विलोचनद्वयीम् उन्मनीमुपगता सभामिमां भावयामि परमेशितावकीम् चक्षुः पश्यतु नेह किञ्चन परं घ्राणं न वा जिघ्रतु श्रोत्रं हन्त शृणोतु न त्वगमपि न स्पर्श मालम्बताम् चक्षुः पश्यतु नेह किञ्चन परं घ्राणं न वा जिघ्रतु श्रोत्रं हन्त शृणोतु न त्वग न स्पर्शं समालम्बताम् चक्षुः
पश्यतु नेह किञ्चन परं घ्राणं न वा जिघ्रतु श्रोत्रं हन्त शृणोतु नः त्वगपि न स्पर्शं समालम्बताम् जिह्वा वेत्तु न वा रसं मम परं युष्मत्स्वरूपामृते नित्यानन्दविघूर्णमानन नयने नित्यं मनो मज्जतु चक्षुः पश्यतु नेह किञ्चन परं घ्राणं न वा जिघ्रतु श्रोत्रं हन्त शृणोतु न त्वगपि न स्पर्शं समालम्बताम् जिह्वा वेत्तु न वा रसं मम परं युष्मत्स्वरूपामृते नित्यानन्दविघूर्णमाननयने नित्यं मनो मज्जतु यस्त्वां पश्यति पार्वती प्रतिदिनं ध्यानेन तेजोमयीम् मन्ये सुन्दरि तत्त्वमेतदखिलं वेदेषु निष्ठां गतम् यस्तस्मिन् समये तवार्चन विधावानन्दसान्द्राशयो यातोऽहं तदभिन्नतां परशिवे योऽयं प्रसादास्तव गणाधिनाथं बटुकं च योगिनीः क्षेत्राधिनाथं च विदिक्चतुष्टये सर्वोपचारैः परिपूज्य भक्तितो निवेदयामो बलिमुक्तयुक्तिभिः गणाधिनाथं बटुकं च योगिनीः क्षेत्राधिनाथं च विदिक्चतुष्टये सर्वोपचारैः परिपूज्य भक्तितो निवेदयामो बलिमुक्तयुक्तिभिः वीणामुपान्ते खलु वादयन्त्यै निवेद्य शेषं खलु शेषिकायै सौवर्णभृङ्गारविनिर्गतेन जलेन शुद्धा चमनं विधेहि ताम्बूलं विनिवेदयामि विलसत्कर्पूरकस्तूरिका जातिपूगलवङ्गचूर्णखदिरैर्भक्त्या समुल्लासितम् स्फूर्जद्रत्नसमुद्गकप्रणीतं सौवर्णपात्रे स्थितैर्दीपैरुज्ज्वलमन्नचूर्णरचितैरारार्तिकं गृह्यताम् काचिद्गायति किन्नरी कलपदं वाद्यं दधानोर्वशी रम्भा नृत्यति केलिमञ्जुलपदं मातः पुरस्तात्तव कृत्यं प्रोज्झ्य सुरस्त्रियो मधुमदव्याघूर्णमाने क्षणम् नित्यानन्दसुधाम्बुधिं तव मुखं पश्यन्ति हृष्यन्ति च ताम्बूलोद्भासि वक्त्रैस्त्वदमलवदनालोकलोल्लासि नेत्रैः ताम्बूलोद्भासि वक्त्रैस्त्वदमलवदनालोकनोल्लासि नेत्रैः चक्रस्थैः शक्तिसङ्घैः परिहृतविषया सङ्गमाकर्ण्यमानम् गीताज्ञाभिः प्रगामं मधुर
समधुरम् बाधितं किन्नरीभिर्वीणाझङ्कारनादं कलय परशिवानन्दसन्धानहेतुः ताम्बूलोद्भासि वक्त्रैस्त्वदमलवदनालोकनोल्लासि नेत्रैश्चक्रस्थैः शक्तिसङ्घैः परिहृतविषया सङ्गमाकर्ण्यमानम् गीतज्ञाभिः प्रकामम् मधुरसमधुरम् बाधितं किन्नरीभिः वीणाझङ्कारनादं कलय परशिवानन्दसन्धानहेतुः ताम्बूलोद्भासि वक्त्रैस्त्वदमलवदनालोकनोल्लासि नेत्रैश्चक्रस्थैः शक्तिसङ्घैः परिहृतविषया सङ्गमाकर्ण्यमानम् गीतज्ञाभिः प्रकामम् मधुरसमधुरं बाधितं किन्नरीभिर्वीणाझङ्कारनादं कलय परशिवानन्दसन्धानहेतुः अर्चाभिधौ ज्ञानलवोऽपि दूरे दूरे तदापादकवस्तु जातं प्रदक्षिणीकृत्य ततोऽर्चनं ते पञ्चोपचारात्मकमर्पयामि यथेप्सितमनोगतप्रकटितोपचारार्चिताम् निजावरणदेवता गणभृतां सुरेशस्थितां कृताञ्जलिपुटो मुहुः कलितभूमिरष्टाङ्गकैर्नमामि भगवत्यहं त्रिपुरसुन्दरी त्राहि माम् विज्ञप्तिरवधेहि मे सुमहता यत्नेन ते सन्निधिं प्राप्तं मामिह कान्दिशीकमधुना मातर्न दूरीकुरु चित्तं त्वत्पदभावनेऽभ्यभिचरेद् दृक्त्वाच मे जातु चेत् तत्सौम्ये स्वगुणैर्वधान यथा भूयो विनिर्गच्छति विज्ञप्तिरवधेहि मे सुमहता यत्नेन ते सन्निधिं प्राप्तं मामिह कान्दिशीकमधुना मातर्न दूरीकुरु चित्तं त्वत्पदभावनेऽभ्यभिचरेद् दृक्वाक्च मे जातु चेत् तत्सौम्ये स्वगुणैर्वधानन यथा भूयो विनिर्गच्छति क्वाहं मन्दमतिः क्वचेदमखिलैरेकान्तभक्तैस्तुतम् ध्यातं देवि तथापि ते स्वमनसा श्रीपादुका पूजनम् कादाचित्कमदीयचिन्तनविधौ सन्तुष्टया शर्मदम् स्तोत्रं देवतया तया प्रकटितं मन्ये मदीयानने नित्यार्चनमिदं चित्ते भाव्यमानं सदा मया निबद्धं विविधैः पद्यैरनुगृह्णातु सुन्दरी
इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतकृतौ त्रिपुरसुन्दरीमानसपूजास्तोत्रं सम्पूर्णम्। इति श्रीजगदम्बिकार्पणमस्तु। ॐ तत्सत्।